श्री गुरुभ्यो नमः। हरिः ओम्। मयरसत च भनलग सम्मितं भ्रमति वाङ्मयं जगति यस्य सजयति पिंगलनाग शिवप्रसादाद् विशुद्धमतिः त्रिगुरुं विद्धि मकारं लघ्वादि समन्वितं यकाराख्यं लघु मध्यमं तुरेफं सकारमन्ते गुरु निबद्धं लघ्वन्त्यं हितकारं चकारमुभयोर्लघुं विजानीयात् आदिगुरुं च भकारं नकारमिह पैंगले त्रिलघुं दीर्घं संयोगपरं तथा स्वरव्यञ्जनान्तमूष्मान्तम् सानुस्वारं च गुरुं क्वचिदवसानेऽपि लघ्वन्त्यम् आदिमध्यावसानेषु यरता यान्ति लाघवं भज सा गौरवं यान्ति मनौ तु गुरुलाघवं त्रिविरामं दशवर्णं षण्मात्रमुवाच पिंगलसूत्रं छन्दो वर्गपदार्थप्रत्ययहेतोश्च शास्त्रादौ धी श्री स्त्री वरासाय कागुहार वसुधास सा ते क्वत कदा सज किं वदभ नहसन गृल गन्ते ध्रादिपरः हे लौ सः ग्लौ अष्टौ वसव इति छन्दः गायत्री दैव्येकम् आसुरी पञ्चदश प्राजापत्याष्टौ यजुषां षट् साम्नां द्विः रुचां त्रिः द्वौ द्वौ साम्नां वर्धेता त्रीं स्त्रीनृचां चतुरश्चतुरः प्राजापत्यायाः एकैकं शेषे जह्यादासुरी तान्युष्णिगनुष्टु बृहति पङ्क्तित्रिष्टुब् जगत्यः तिस्रस्तिस्रस्सनाम्य एकैका ब्राह्म्यः प्राग्यजुषा मार्ष्य इति पादः इयादिपूरणः गायत्र्या वसवः जगत्या आदित्याः विराजो दिशः त्रिष्टुभो रुद्राः एकद्वित्रिचतुष्पादुक्तपादम् आद्यञ्चतुष्पादृतुभिः क्वचित्त्रिपादृशिभिः सापादनिचृत षट्कसप्तकयोर्मध्येष्टावतिपादनिचृत द्वौ नवकौ षट्कश्च नागी विपरीता वाराही षट्कसप्तकाष्टकैर्वर्धमाना विपरीता प्रतिष्ठा तृतीयं द्विपाज्यागतगायत्राभ्याम् त्रिपात्रैष्टुभैः उष्णिग्गायत्रौ जागतश्च ककुं मध्ये चेदन्त्यः पुर उष्णिक् पुरः परोष्णिक् परः चतुष्पादृशिभिः अनुष्टुब्गायत्रैः त्रिपात् क्वचिज्जागताभ्याञ्च मध्येऽन्ते च बृहती जागतस्त्रयश्च गायत्राः पथ्या पूर्वश्चेत्तृतीयः न्यङ्कुसारिणी द्वितीयः स्कन्धोग्रीवीक्रौष्टुकेः उरो बृहती या स्कस्यात् उपरिष्टाद्बृहत्यन्ते पुरस्ताद्बृहती पुरः क्वचिन्नवकाश्चत्वारः वैराजौ गायत्रौ च त्रिभिर्जागतैर्महाबृहती
सतो बृहति ताण्डिनः पंक्तिरेजागतौ गायत्रौ च पूर्वौ चेदयुजौ सतः पंक्तिः विपरीतौ च आस्तारपंक्तिः परतः प्रस्तारपंक्तिः पुरतः विष्टारपंक्तिरन्तः संस्तारपंक्तिर्बहिः अक्षरपंक्तिः पञ्चकाश्चत्वारः द्वावप्यल्पशः पदपंक्तिः पञ्च चतुष्कषट्कौ त्रयश्च पथ्या पञ्चभिर्गायत्रैः जगति षड्भिः एकेन त्रिष्टुब् ज्योतिष्मति तथा जगति पुरस्ता ज्योतिः प्रथमेन मध्ये ज्योतिर्मध्यमेन उपरिष्टा ज्योतिरन्त्येन एकस्मिन् पञ्चके छन्दः शङ्कुमति षट्के ककुदुमति त्रिपादनिष्ठमध्या पिपीलिकमध्या विपरीतायवमध्या ऊनाधिकेनैकेन निषृद्भुरिचौ द्वाभ्यां विराट् स्वराजौ आदितः सन्दिग्धे देवतादितश्च अग्निः सविता सोमो बृहस्पतिर्मित्रा वरुणावीन्द्रो विश्वे देवा देवताः स्वराः षड्जर्षभगान्धारमध्यमपञ्चमधैवतनिषादाः सितसारङ्गपिशङ्खकृष्णनीललोहितगौरावर्णाः आग्निवेश्यकाश्यपगौतमाङ्गिरसभारगवकौशिकवासिष्ठानि गोत्राणि श्यामान्यतिच्छन्दांसि रोचनाभाः कृतयः अनुक्तानाङ्कामतो वर्ण इति चतुश्शतमुत्कृतिः चतुरश्चतुरस्त्यजेदुत्कृतेः तान्यभिसव्याप्रेभ्यः कृतिः प्रकृत्या चोपसर्गवर्जितः धृत्यष्टिशक्वरी जगत्यः पृथक् पृथक् पूर्वत एतान्ये वैशां द्वितीयं द्वितीयमतितः अथ लौकिकम् आत्रैष्टुभाच्चयदार्शम् पादश्चतुर्भागः यथा वृत्तसमाप्तिर्वा लस्समुद्रागणः गौगन्तमध्यादिर्लश्च स्वरार्धं चार्यार्धम् अत्रायुङ्नज षष्ठोज ह्लौ वाक् ह्लौ चेत्पदन्वितीयादिक् सप्तमः प्रथमादिक् अन्त्ये पञ्चमः षष्ठश्चल त्रिषु गणेषु पादः पथ्याद्ये च विपुलान्या चपला द्वितीयचतुर्थौ मध्ये चौ पूर्वे मुखपूर्वा जघनपूर्वेतरत्र उभयोर्महाचपला आद्यर्धसमागीतिः अन्त्येनोपगीतिः उत्क्रमेणोद्गीतिः अर्धेवसुगण आर्यागीतिः वैतालीयन् विस्वरा अयुक्पादे युग्वसवोऽन्तेर्लगः गौपच्छन्दसिकम् आपातलिकाभगौग शेषे परेण युङ्न साकम् षट्चामिश्रायुजि पञ्चमेन पूर्वः साकम् प्राच्यवृत्तिः अयुक्तृतीयेनोदीच्य वृत्तिः आभ्यां युगपत्प्रवृत्तकम् अयुक्चारुहासिनी युगपरान्तिका गन्ताद्विर्वसवो मात्रा समकल्नवमः द्वादशश्च वा नवासिका
विश्लोक पंचमाष्टमौ चित्रा नवमश्च परयुङ्क्तेनोपचित्रा एभिः पादाकुलकं गीत्यार्यालः शिखा विपर्यस्तार्धा लः पूर्वश्चेत् ज्योतिः गश्चेत् सौम्या चूलिकैकान्नत्रिंशदेकत्रिंशगन्ते ग साङ्ग्येन न समालाङ्ग्ल इति वृत्तं सममर्धसमं विषमं च समन्तावत्कृत्वः कृतमर्धसमं विषमं च राश्यूनं ग्लिति समानी ल्गिति प्रमाणी वितानमन्यत पादस्यानुष्टुप् वक्त्रं न प्रथमात्स्नौ द्वितीयचतुर्थयोरश्च वान्यत यच्चतुर्थात् पथ्यायुजो च विपरीतैकीयं चपलायुजो न विपुलायुग्लः सप्तमः सर्वतस्सैतवस्य भ्रहून्तौ च प्रतिपादं चतुर्वृद्ध्यापदचतुरूर्ध्वम् गावन्त आपीडः गावादौ चेत् प्रत्यापीडः प्रत्यापीडो गावादौ च प्रथमस्य विपर्यासे मञ्जरीलवल्यमृतधाराः उद्गतामेकतसजौ स्लौंसौ जौ भनौ जलौक्सजौ सजौ ग तृतीयस्य सौरभकर्णौ भगौ ललितन्नौ सौ उपस्थितं प्रचुपितं पृथगाद्यमसौ जुभौगौ स्नौ जरौ गनौ स्नौ जौ य वर्धमानं तृतीयेनौ स्नौंसौ शुद्धविराळऋषभन्तचराः अर्धे उपचित्रकंसौ स्लौ भौ भगौ ग धृतमध्याभौ भगौ गजौ ज्यौ वेगवती सौ स्गौ भौ भगौ ग भद्रविराट्यौर्गौं सौज गौ ग केतुमतीजौजौ भ्रौन् गौ ग आख्यानकीतौजौज गौ ग विपरीताख्यानकीजतौज गौ गतौज गौ ग हरिणप्लुतासौ स्लौभौ भ्रौ अपरवक्त्रन्नौर्लौजौ जरौ पुष्पिताग्रहनौर्यौजौ जरौ ग यवमतीर्जौर्जौ जरौ जरौ ग शिखैकान्नत्रिंशदेकत्रिंशदन्ते ग खञ्जा महत्ययुजीति यतिर्विच्छेदः तनुमध्यात्यौ कुमारललिताज्सौ ग माणवका क्रीडितकम्भतौ लगौ चित्रपदाभौ गौ विद्युन्मालामौ गौ भुजगशिशुभृतानौ म हलमुखीरनौ स शुद्ध विराण्मसौ जगौ पणवों नौ गौ रुकमवती भमौज गौ मयूरसारिणीरजौर गौ मत्तांभौज गौ उपस्थिता जौज गौ एकरूपं सौ जगौ ग इन्द्रवज्रातौ जगौ ग उपेन्द्रवज्राजतौ जगहू ग वाद्यन्तावुपजातयः दोधकम्भौ भगौ ग
शालिनीं तौत गौक समुद्र ऋषयः वातोर्मीं भौत गौक च भ्रमर विलसितं भौन् लौग रथोद्धतारनौर्लौग स्वागतारनौ भुगौग वृत्तानौजगौग श्ये नीरजौर्लौग जगति वंशस्थाजतौ जरौ इन्द्रवंशातौ जरौ द्रुतविलम्बितं भौ भ्रौ तोटकंसः पुटो नौम्यौ वसुसमुद्राः जलोद्धतगतिर्जसौजसौरसरतवः भुजङ्गप्रयातञ्यः स्रग्विणीरः प्रमिताक्षराजौसौ वैश्वदेवीमौ याविन्द्रियऋषयः नवमालिनीञ्जौभ्यः विति प्रहर्षिणीं नौ जौ त्रिकदशकौ रुचिराज भौजौ समुद्र नवकौ मत्तमयूरां तौ यसौग असंबाधां तौ सौगाविन्द्रिय नवकौ अपराजितानौरुसौल्गौ स्वर ऋषयः प्रहरणकलितानौ भनौल्गौ च वसन्ततिलकाद्भौजौगौ सिंहोन्नताकाश्यपस्य उद्धरशिणीसैतवस्य चन्द्रावर्तानौ नौ स मालरतु नवकौ चेत मणिगुणनिकरो वस्वृषयः मालिनी नौम्यौ च ऋषभगजविलसितं भ्रौनौन्गौ स्वरनवकौ हरिणीं सौं रौ स्लौ ग्रससमुद्र ऋषयः पृथ्वीजसौजसौ यलौ वसुनवकौ वंशपत्रपतितं भ्रौन् भौन् लौग्दिगृषयः मन्दाक्रान्तां भौन्तौद्गौक् समुद्ररतुस्वराः शिखरिणीयमौन् सौभ्लौघृतुरुद्राः कुसुमितलतावेल्लितां तौन्यौ याविन्द्रियरतुस्वराः शार्दूलविक्रीडितं सौजसौ तौगादित्यऋषयः सुवदनाम्रौ भ्नौ भौल्गौ स्वर ऋषिरसाः ग्लितिवृत्तं स्रग्धराम्रौ भ्नौ यौ यत्रिः सप्तकाः मन्द्रकं भ्रौन्रौन्रौन् गौदिगादित्याः अश्वललितञ्जौ भुजौ भुजौ भ्लौ गृद्रादित्याः मत्ता क्रीडामौत् नौ नौन्लौ वसुपञ्चदशकौ तन्वीभतौन्सौ भौन्यौ द्विरादित्याः क्रौञ्च पदाभमौस्भौ नौ नौ भूतेन्द्रियवस्वृषयः भुजङ्गविजृम्भितं मौत् नौ नौरुसौल्गौ वसुरुद्रऋषयः अपवाहकों नौ नौ नौन्सौगौ नवकरतुरसेन्द्रियाणि दण्डको नौरः प्रथमश्चण्डवृष्टिप्रयातः अन्यत्र रातमाण्डव्याभ्यां शेषः प्रचित इति अत्रानुक्तं गाथा द्विकौ ग्लौ मिश्रौ च पृथग्ला मिश्राः वसवस्त्रिकाः लरधे सैके ग प्रतिलोमगुणं द्विरलाद्यं ततोग्ये कञ्चह्यात द्विररधे रूपेशून्यं द्विशून्ये तावदरधे तद्गुणितं
द्विर्द्व्यूनं तदन्तहनां एकोनेद्धा परेपूर्णं परेपूर्णमिति मयद्वादशधीः पञ्चदशच्छन्दश्षोडशपादः परोष्णिक् प्रस्तारपङ्क्तिर्विंशतिर्विंशतिरेकविंशतिर्देवतादितोऽष्टौ चतुःशतं षष्ठो विंशतिर्विंशतिर्युगपरान्तिका त्रयोदशवृत्तङ्गा वादौ विंशतिर्विंशतिर्यवमतीत्रीणि यतिर्विंशतिर्वातोर्मीमष्टादशप्रहर्षिणि विंशतिश्शार्दूलविक्रीडितं पञ्चदशात्रानुक्तं सप्तदशाष्टादश हरिः ॐ।